कूर्माञ्चलमन्दिरेषु देवदर्शनम्। देवभूमिः इति नाम्ना प्रसिद्धम् उत्तराखण्डराज्यं भारतस्य उत्तरस्यां दिशि हिमालयस्य सन्निधौ स्थितम् अस्ति। युक्तम् एव एतस्य नाम, यतः मन्दिराणां बाहुल्यम् अस्यां भूमौ। केदारबदरीनाथमन्दिरे को वा न जानाति। अनेकानि अन्यानि देवस्थलानि अपि अस्मिन् प्रदेशे सन्ति, यानि अनाकर्णितानि प्रायः। पुरा अत्र कत्युरीवंशः शास्ति स्म। आदौ एतद्वंशीयाः राजानः स्वदेशस्य नाम भगवतः विष्णोः अवतारं मनसि निधाय कूर्माञ्चलः इति कृतवन्तः। कालान्तरे सः एव देशः कुमाऊँ नाम्ना प्रसिद्धिम् आप्नोत्। एतानि मन्दिराणि अस्य क्षेत्रस्य सांस्कृतिकपरम्परायां महत्त्वपूर्णानि। मन्दिराणां निर्माणं 7–11 शताब्दीषु कृतम्। वैशिष्ट्यं नाम, तस्मिन्नेव काले दक्षिणभारते चालुक्यराजैः अपि बहूनां मन्दिराणां निर्माणं कृतम्। इत्थं दिग्द्वयेऽपि युगपत् देवायतनोत्पत्तिः काकतालीयम् उत कस्माच्चित् विशेषकारणादिति न ज्ञायते। जागेश्वरधाम उत्तराखण्डराज्यस्य अल्मोडाजनपदे स्थितम् एतत् जागेश्वरधाम शिवमन्दिरं समुद्रतलस्य उपरि 200–600 पादमितेन औन्नत्येन विराजते। जटागङ्गायाः तीरे देवदारुवृक्षेषु स्थिते अस्मिन् धाम्नि 24,100 अत्यन्तं रमणीयानि देवायतनानि सन्ति। धाम्नः परिसरे प्रसिद्धं मुख्यज्योतिर्लिङ्गं नागेशाख्यं विद्यते, यत् 12 ज्योतिर्लिङ्गेषु अन्यतमं गण्यते। यथा शिवमहापुराणस्थः कश्चन श्लोकभागः अस्मान् ज्ञापयति। सेतुबन्धेतु रामेशं नागेशं दारुकावने इति। अस्य मन्दिरस्य प्राङ्गणे अपौरुषेयम् अपि किञ्चन विद्यते। मूले एकत्वेन उत्पन्नः देवदारुवृक्षः अग्रभागे द्विधा भूत्वा शिवपार्वती इति ईश्वरैकदृष्टिभिः भक्तैः कीर्त्यमानः सर्वान् अनुगृह्णाति। इतः अनतिदूरे वर्तमाने ब्रह्मकुण्डे स्नानं कृत्वा मन्दिरदर्शनपरिपाटी अनुसरणीया भवति। प्रथमं नागेशमन्दिरं, तदनन्तरं क्रमेण दक्षिणामुखी हनुमन्मन्दिरं, नीलकण्ठमन्दिरं, सूर्यमन्दिरं, नवग्रहमन्दिरं, पुष्टिमातृमन्दिरं, मृत्युञ्जयमन्दिरं, हवनकुण्डं, लाकुलिशामन्दिरं, तारकेश्वरमन्दिरं, केदारनाथमन्दिरं, नवदुर्गामन्दिरं, तदनन्तरं पुनः नागेशमन्दिरं, ततः बटुकभैरवमन्दिरं, कुबेरमन्दिरं च इति। मन्दिरस्य समीपे भारतीयपुरातत्त्वसर्वेक्षणविभागेन सञ्चाल्यमानः सङ्ग्रहालयः कश्चन अस्ति, यस्मिन् पुरा मन्दिरेषु प्रतिष्ठिताः मूर्तयः प्रदर्श्यन्ते। तासु नवग्रहमूर्तयः, उमामहेश्वरमूर्तिः, देवीमूर्तिः च विशेषेण उल्लेखम् अर्हन्ति। एतासां निर्माणकालः नवमशताब्द्याः आरभ्य 13 शतकं यावदिति गण्यते शास्त्रज्ञैः। न्यायदेवगोलुमन्दिरं जागेश्वरधाम्नः अल्मोडागमनमार्गे एव चितयीमन्दिरम् अस्ति, यस्मिन् बहूनाम् इष्टदेवः गोलुदेवः
गौडभैरवरूपेण आराध्यते। अस्य धनुर्धारिणः गोलूदेवस्य वाहनं श्वेताश्वः। अस्मिन् प्रदेशे काचित् कथा प्रसिद्धा। कत्युरीवंशे जन्म प्राप्तवान् कश्चन राजशिशुः अनाथवत् अमातृभिः ईर्ष्यालुराज्ञीभिः राज्यात् बहिः त्यक्तः। तस्य स्थाने कश्चन पाषाणखण्डः च स्थापितः आसीत्। कदाचित् सः बालः केनचित् काष्ठाश्वेन नदीतीरे जलं पाययितुं प्रयतमानः राजाधिकारिभिः दृष्टः। कथं कोऽपि काष्ठाश्वः जलं पिबति इति तैः पृष्टे सति सः बालः उक्तवान्, यदि राज्ञी पाषाणबालं प्रासूयत तर्हि एषः अश्वः जलं पातुं शक्नोति किल इति। एषः एव राजकुमारः इति ज्ञात्वा अधिकारिणः तं राज्यम् आनीतवन्तः। गतवति काले सः तस्य प्रदेशस्य न्यायप्रियः राजा अभूत्। अयं बालः एव गोलूदेवः। प्रादेश्यम् अनपेक्ष्य तत्कीर्तिम् आकर्णितवद्भिः सर्वैः जनैः गोलूदेवः न्यायदेवः मन्यते, आद्रियते च। जनाः स्वकीयानां क्लेशानां निवारणार्थम् एतत् मन्दिरम् आगच्छन्ति। इदं मन्दिरं साक्षात् न्यायालयः एव मन्यते इत्यस्य प्रमाणं मन्दिरगर्भगृहं परितः दृश्यते। सामान्यकागदेषु लेख्यपत्रेषु वा न्यायप्रार्थनाः लिखिताः मुद्रिताः वा सर्वत्र भक्तैः लम्ब्यन्ते। यदा मनःकामना पूर्णा भवति तदा ते विश्वासिनः देवाय कांस्यघण्टां समर्पयन्ति। तासाम् अपि लम्बमानः राशिः अत्र मन्दिरमुख्यद्वारात् एव दृश्यते। वृद्धादित्यमन्दिरम् कोणार्कसूर्यमन्दिरवत् भारते आहत्य उपषष्ठानि सूर्यमन्दिराणि सन्ति। तेषु अन्यतमं कटरमल्लसूर्यमन्दिरं यत् अल्मोडानगरात् 16 किलोमीटर् मिते दूरे स्थितम्। एतस्य अन्यत् नाम वृद्धादित्यमन्दिरम्। 9व्यां शताब्द्यां कत्यूरीवंश्येन कटरमल्लेन निर्मितम् एतत् मन्दिरं परितः प्रायः 44 उपमन्दिराणि सन्ति। 10म्याः शताब्द्याः प्राचीनमूर्तिः अस्मात् परिसरात् चोरिता अभवत्। एतस्मात् कारणात् मन्दिरस्य द्वाराणि पटलानि इति सर्वसम्पत् देहलीनगरस्थं राष्ट्रीयसङ्ग्रहालयं प्रति रक्षणाय नीता। गर्भगृहे वर्तमानः विग्रहः 12व्याः शताब्द्याः अस्ति। 58-900तमे वर्षे एतत् मन्दिरं राष्ट्रीयमहत्वस्य स्मारकं घोषितम्। वैद्यनाथमन्दिरम् अल्मोडानगरात् 52 किलोमीटर् मिते दूरे अस्ति। कौसानी इति नगरम्। स्वामी विवेकानन्देन गान्धिमहात्मना च अस्मिन् नगरे समयः यापितः। महात्मना भारतस्य स्विट्ज़र्ल्याण्ड् इति अस्य नामकरणं कृतं, यतः इतः हिमाच्छादितानि पर्वतशिखराणि सुन्दराणि दृश्यन्ते। अस्मात् नगरात् 15 किलोमीटर् मिते दूरे वैद्यनाथरूपिणः शिवस्य मन्दिरम् 18 उपमन्दिरसहितं शोभते। मुख्यमन्दिरे देवीपार्वत्याः उन्नता प्रतिमा अस्ति, यां परितः 26 तस्याः एव लघुप्रतिमाः सन्ति। मुख्यमन्दिरात् बहिः ध्यानस्थस्य कालभैरवस्य
बृहती प्रतिमा अस्ति। पौराणिककथानुसारं शिवपार्वत्योः विवाहः गोमती-गरुडगङ्गयोः सङ्गमे अत्र एव अभवत्। एवम् एतानि मन्दिराणि अतीतस्य कथाः कथयन्ति कालस्य रक्षकाः इव तिष्ठन्ति। प्रत्येकं शिला मानवस्य भक्तेः च कलात्मकतायाः च शाश्वतान्वेषणस्य च गाथाः प्रतिध्वनयति।